नमो नमः वामदेवाय नमः शेषाय नमः शेषाय नमः कालाय नमः कपटिकर्णाय नमः बलाय नमः बलप्रदनाय नमः मनोन्मण्याय नमो नमः अघोरेभ्यो तघोरेभ्यो घोरघोरघोरेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ईशानां सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणोऽधिपते ब्रह्मासे अस्तु सदाशिवो मे अंश अंशाय विद्महे महांसाय धीमहि तन्नो अंशः प्रचोदयात् सन्नो विद्यासम्पूर्णः सन्नो भवत्तर्यमा सन्नो इन्द्रो बृहस्पतिः सन्नो इन्द्रो रुद्रमः नमो ब्रह्मणे नमस्ते वायः त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि रुदं वदिष्यामि सत्यं वदिष्यामि तन्माना भवेत् तद्भक्तार् भवेत् अवधवान् अवधवस्तारम् अवधशास्तारम् अवधलोकाधारम् ॐ शान्ति शान्ति शान्तिः दक्षं योराय धीमहि गातुं दिशाय गातुं चक्रवर्तिः देविष्णुः नमस्ते अस्तु रुद्ररूपेभ्यः ॐ शान्ति शान्ति शान्तिः शगना भवतु शगना गुणन्तु सगजेच्छं द्रवावगे देविष्टिमातमस्तु भाविद्महे ॐ शान्ति शान्ति शान्तिः हरि ओम् यो मां पुष्पं वेद पुष्पवान् प्रजावान् पशुवान् नमते चन्द्रमावान् अवान् पुष्पं एवं वेद आयुधनवान् ममते दर्शम् अवम् आयुधनं वेद हृद्यम् अवम् आयुधनं वेद योगामवम् आयुधनं वेद सर्वम् अवम् आयुधनं वेद एवं वेद आयुधनवान् ममते अखिलाण्डकोटि ब्रह्माण्डनायक श्री ललिता परमेश्वरी वेदोत्तर मंत्र पुष्पांजनां समर्पयामि।